शेर् कृत्वा अस्माभिः पाठ्यते। अस्माभिः न मया इदानीम् अत्र वर्गे मया पाठ्यते, अतः चिन्ता नास्ति। तत्रापि भूषणसारः इति मूलभागः अस्ति, तस्य व्याख्यानमस्ति, किन्तु पाठस्तु केवलं मूलभागस्यैव क्रियते, मूलभागस्यैव व्याख्यानं क्रियते। तस्य यदि पुस्तकं नास्ति चेत् भवन्तः प्रिण्ट् औट् वा स्वीकुर्वन्तु, अन्यथा वेदान्त बुक् हौस् मध्ये, यदि बेङ्गळूरु नगरे वसन्ति चेत् वेदान्त बुक् हौस् मध्ये भूषणसारपुस्तकस्तु मिलति, तत्र भवन्तः स्वीकर्तुं शक्नुवन्ति। यदि तस्य कृते नास्ति अवकाशः तर्हि भवन्तः प्रिण्ट् औट् स्वीकृत्य स्थापयन्तु। तत्र प्रतिदिनम् अपि लिङ्क् उद्घाट्य पठनम् इति तु तत्र क्लेशः एव भवति, अतः प्रिण्ट् औट् स्वीकृत्य तत्र भवन्तः द्रष्टुमर्हन्ति। अन्ये संशयाः सन्ति वा? वेदांत बुक् हौस् वा? वेदांत बुक् हौस् सत् बेङ्गळूरु। बेङ्गळूरु सत् वेदांत बुक् हौस्। अन्यथा आन्लैन् मध्ये अपि क्रेतुं शक्यते। प्रिण्ट् औट् आन्लैन् मध्ये वा? वेदांत बुक् हौस् तु बेङ्गळूरु नगरे अस्ति, अन्यथा आन्लैन् द्वारा अपि भवन्तः क्रेतुम् अर्हन्ति। पुस्तकस्य नाम किं? भूषणसारः। भूषणसारः, सत्यं, भूषणसारः। किं मुखपटं प्रेषणीयं वा? कः लिखितवान्? सर्वम् उच्यते, इदानीम् उच्यते। पुस्तकस्य नाम, चित्रं प्रेषयिष्यामि, पश्यन्तु। महोदय, अत्र बहवः व्याख्याने सन्ति। अत्र तदेव बहूनि व्याख्यानानि सन्ति भूषणसारस्य। मया इदानीं द्वयोः व्याख्यानयोः लिङ्क् मया प्रेषितम्। एकं भैमी इति दृष्टम्। आम्, एकं भैमी इति अस्ति, दृष्टं वा? No ma'am. तत्र पठन्तु, तद् पठन्तु इति मया सजेस्ट् क्रियते। You are showing the screen. किं किमपि न दृश्यते महोदय। प्रश्नः नावगतः। किमपि न दृश्यते इति भवती किमपि इदानीं प्रेषयतु, पश्यन्तु। पुस्तकस्य नैव इतोपि न दर्शितवती अहं। गणे तत्र भूषणसारपुस्तकस्य एकम् इमेज् प्रेषितवती। दृष्टम्, इदानीं दृष्टम्। दृश्यते महोदय। अत्र अहं स्क्रीन् शेर् न कृतवती, गणे प्रेषितवती, वाट्सप् ग्रूप् मध्ये प्रेषितवती। महोदय, एतत् पुस्तकस्य पश्यामि महोदय। तदेव पुस्तकस्य बहूनि व्याख्यानानि सन्ति। दृष्टं खलु? आम्, एतत् हिन्दी वा संस्कृतव्याख्यानं? पुस्तकस्य बहूनि व्याख्यानानि सन्ति। संस्कृतव्याख्यानानि बहूनि सन्ति, पुनः हिन्दी व्याख्यानानि अपि बहूनि सन्ति। तत्र संस्कृतव्याख्यानेषु प्राभाकरीयव्याख्यानम् इति किञ्चित् व्याख्यानमस्ति। तत् ई-बुक् मध्ये, ई-बुक् आन्लैन् मध्ये मिलति। तत्र किञ्चित् सरलशैल्या विषयः निरूपितः। तदपेक्षया हिन्दी व्याख्यानद्वयमस्ति पुस्तकस्य। एकं तु सुबोधिनी व्याख्यानम्, इदानीं मया यत् प्रेषितं, यस्य पुस्तकस्य इमेज् प्रेषितं, तत्र तु सुबोधिनी व्याख्यानम् इति अस्ति। सुबोधिनी इति हिन्दी व्याख्यानमस्ति। तत्र अत्यन्त सरलभाषया विषयाः निरूपिताः सन्ति। तत् भवन्तः पठितुम् अर्हन्ति इति एकः। पुनः भैमी व्याख्यानम् इति द्वितीयव्याख्यानमस्ति। परन्तु भैमी व्याख्यानं केवलं प्रथमप्रकरणस्यैव अस्ति, धात्वर्थप्रकरणस्यैव भैमी व्याख्यानमस्ति। अतः तदपि भवन्तः रेफर् कर्तुं शक्नुवन्ति। तदपि हिन्दी व्याख्यानमेव। पुनः संस्कृतव्याख्यानानि बहूनि सन्ति। प्राभाकरीयं, प्रभाव्याख्यानं, दर्पणव्याख्यानं, बहूनि व्याख्यानानि सन्ति। परन्तु अस्मिन् स्तरे भवन्तः तत् पठितुं न शक्नुवन्ति। अतः संस्कृतव्याख्यानं मया नोच्यते, हिन्दी व्याख्यानं पठन्तु। यदि तदपि मास्तु चेत् कक्षां शृण्वन्तु। कक्षायां तु मया अवश्यं पाठ्यते, तत् शृण्वन्ति चेदपि अलं, चिन्ता नास्ति। व्याख्यानम् अपेक्षितमेव इति आग्रहः नास्ति।
अस्तु इति विषयः। इदानीम् अद्य साक्षात् भूषणसारः नैव पाठ्यते, किञ्चित् पीठिकारूपेण कश्चन विषयः अत्र निरूप्यते। स्क्रीन् शेर् करोमि, पश्य। अस्तु, तत्र कथं भूषणसारः ग्रन्थः कथम् उद्भूतः, कथम् आविर्भूतः इति अस्माकं किञ्चित् ज्ञानं स्यात्। अस्य ग्रन्थस्य बैक्ग्रौण्ड् अस्माकं ज्ञातं स्यात्। अतः किञ्चित् पीठिकारूपेण कश्चन विषयः उच्यते। तत्र वयं जानीमः एव चत्वारः वेदाः, ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदश्चेति चत्वारः वेदाः। एवमेव षट् वेदाङ्गानि शिक्षा, व्याकरणं, छन्दः, निरुक्तं, ज्योतिषं, कल्पः, षट् इति षडङ्गानि सन्ति। एतेषु षडङ्गेषु मध्ये व्याकरणं प्रधानं भवति। शिक्षा, व्याकरणं, छन्दः इति श्लोके षट् अङ्गानि निरूपितानि। तेषु मध्ये व्याकरणं प्रमुखं भवति। अतः एव उच्यते मुखं व्याकरणं स्मृतं। मुखं, मुखं नाम वेदपुरुषस्य मुखस्थानीयं, मुखतुल्यं भवति व्याकरणशास्त्रम्। अतः षडङ्गेषु व्याकरणम् अतीव प्रधानम्। तत्र व्याकरणं नाम किम् इति चेत् व्याकरणं बहुविधं वर्तते। तदेव अत्र लिखितम्। ऐन्द्रं, चान्द्रं, काशकृत्स्नं, कौमारं, शाकटायनं, सारस्वतं च आपिशलं, शाकल्यं, पाणिनीयकम् इति बहूनि व्याकरणानि उपलभ्यन्ते। ऐन्द्रं व्याकरणमस्ति, चान्द्रं व्याकरणमस्ति, काशकृत्स्नं व्याकरणमस्ति। इत्थञ्च अस्मिन् श्लोके यानि यानि उक्तानि तानि सर्वाण्यपि व्याकरणान्येव। परन्तु अस्माभिः किं व्याकरणं पठ्यते अस्मिन् वर्गे इति चेत् अस्माभिस्तावत् पाणिनीयं व्याकरणं पठ्यते। नवविधानि व्याकरणानि यद्यपि सन्ति, परन्तु अधुना सम्प्रदाये तु पाणिनीय व्याकरणस्यैव अध्ययनं क्रियते। एते न सन्ति इति नास्ति, किन्तु ऐन्द्रव्याकरणस्य अध्ययनं कुत्रापि बाहुल्येन नास्ति। चान्द्रव्याकरणमपि बहुधा यत्र कुत्रापि न पठ्यते, परन्तु सर्वत्रापि पाणिनीयव्याकरणमेव पठ्यते। तर्हि कः तत्र विशेषः अस्ति? नवविधव्याकरणानि सन्ति चेदपि तानि सर्वाणि व्याकरणानि त्यक्त्वा पाणिनीयव्याकरणमेव कुतः पठ्यते इति चेत् पाणिनीयव्याकरणस्य कश्चन विशेषः वर्तते। कः विशेषः इति चेत् पाणिनिः शब्दानाम् अन्वाख्यानं, शब्दानां व्याख्यानं करोति। पाणिनिः किं करोति इति चेत् शब्दानां व्याख्यानं नाम रामः इति शब्दः अस्ति। रामः इति शब्दे कः प्रत्ययः, का प्रकृतिः? हरिशब्दः कः प्रत्ययः, का प्रकृतिः? मध्ये कानि कानि कार्याणि भवन्ति? प्रकृतिः, प्रत्ययः। तयोर्मध्ये कानि कानि कार्याणि भवन्ति? इत्येवं रीत्या शब्दस्य व्याख्यानं पाणिनिः करोति। तत्र शब्दः द्विविधः भवति। शब्दः द्विविधः, लौकिकः प्लस अलौकिकः। लौकिकशब्दाः, अलौकिकः नाम वेदे विद्यमानाः शब्दाः। वेदमन्त्रादिषु ये शब्दाः सन्ति ते अलौकिकाः शब्दाः, वैदिकाः शब्दाः इति कथ्यन्ते। लौकिकाः, वैदिकाः।
तत्र लौकिकशब्दानामपि व्याख्यानं पाणिनिना कृतमस्ति, वैदिकशब्दानामपि व्याख्यानं पाणिनिना कृतमस्ति। लौकिक वैदिक उभयविधशब्दानां व्याख्यानं पाणिनिः करोति। अतः एव पाणिनीयव्याकरणं श्रेष्ठमिति कथ्यते। तस्यैव अध्ययनं सर्वत्रापि क्रियते। एष एव विशेषः। कुतः नवविधेषु व्याकरणेषु सत्सु अपि पाणिनीयव्याकरणमेव पठ्यते कुतः इति चेत् एष एव विशेषः। एषः नाम पाणिनिः लौकिकशब्दानामपि व्याख्यानं करोति, वैदिकशब्दानामपि व्याख्यानं करोति। अतः पाणिनीयव्याकरणमेव अधुना सर्वत्र पठ्यते। ऐन्द्रव्याकरणं चान्द्रव्याकरणं काशकृत्स्नव्याकरणम् इति कुत्रापि नास्ति। यच्च अस्माभिः एतावत् पर्यन्तम् ईषत् श्रुतं खलु संस्कृतव्याकरणं, तत्सर्वमपि पाणिनीयव्याकरणमेव। अन्येषां व्याकरणानां श्रवणम् अस्माभिः नैव क्रियते इति पाणिनीयव्याकरणस्य विशेषः। किञ्च इदं संस्कृतव्याकरणम् इति यदुच्यते तत् त्रिमुनिव्याकरणम् इति कथ्यते। त्रिमुनिव्याकरणम् अत्र दर्शितं। त्रिमुनिव्याकरणं केवलं पाणिनेः विचाराः एव अत्र न सन्ति। तेन सह कात्यायनः अस्ति, पतञ्जलिमहर्षयश्च अत्र सन्ति। त्रिमुनिव्याकरणं पाणिनिः प्लस कात्यायनः प्लस पतञ्जलिः। एतेषां त्रयाणामपि मुनीनाम् अभिप्रायः अस्मिन् व्याकरणे विचार्यते। तत्र पाणिनिना किं कथितम् इति चेत् पाणिनिना अष्टाध्याय्यां सूत्राणि प्रणीतानि, कात्यायनेन वार्तिकानि प्रणीतानि सन्ति। एवमेव पतञ्जलिमहर्षिणा महाभाष्यं विरचितम्। अतः पाणिनिविरचितसूत्राणि अपि अस्माभिः पठ्यन्ते, वार्तिकाणामपि अध्ययनं क्रियते, महाभाष्यस्यापि अध्ययनं क्रियते। एतेषां त्रयाणां मुनीनामपि अभिप्रायः अस्मिन् व्याकरणे विचार्यते। अतः एव त्रिमुनिव्याकरणं पाणिनि प्लस कात्यायन प्लस पतञ्जलि मुनिभिः प्रणीतं त्रिमुनिव्याकरणम् इति व्याकरणस्य संस्कृतव्याकरणस्य कश्चन विशेषः। अत्र केवलं पाणिनीयसूत्राणामेव प्राशस्त्यं नास्ति, तेन सह वार्तिकाणामपि प्राशस्त्यमस्ति, महाभाष्यस्यापि प्राशस्त्यमस्ति। अतः एव युष्माकं सिलेबस् मध्ये महाभाष्यम् इति किञ्चित् पत्रमपि अस्माभिः संस्थापितम्। वार्तिकाणां सपरेट् अध्ययनम् इति कुत्रापि नास्ति, किन्तु महाभाष्ये एव वार्तिकाणामपि अध्ययनं भवति। तत्रैव महाभाष्ये एव वार्तिकाणामपि उल्लेखः भवति। अतः त्रिमुनिव्याकरणम्। ज्ञायते वा? आं महोदय। पुनः वक्तव्यं? पुनः वक्तव्यं वा? स्पष्टं। स्पष्टं। यदि न ज्ञायते चेत् पृच्छन्तु, मम चिन्ता नास्ति। वारद्वयं वा वारत्रयं वा वारचतुष्टयम् अहं वदामि। किन्तु पुनः अन्ते मा वदन्तु। सर्वं वर्गः यदा समाप्यते भवत्या यदुक्तं तद् ईषदपि नावगतम् इति यदि वदन्ति चेत् अहमपि किमपि कर्तुं न शक्नोमि। यदि तत्र अवगमनं न भवति चेत् वदन्तु, चिन्ता नास्ति। अहं पुनः मन्दं पुनः वक्तुं यथा ज्ञायते वा? ज्ञायते। स्लैड् वाट्साप् मध्ये शेर् कुर्वन्तु महोदय। स्लैड् अत्र रेकार्ड् अस्ति खलु, अत्रैव श्रोतव्यम्। एतत्तु पुनः प्रतिदिनं स्लैड् शेर् तु न क्रियते। अत्र अद्य तु अवश्यं चेत् शेर् करोमि, यतोहि अद्य रेकार्ड् आप्शन् नास्ति। इतः परं तु स्लैड् शेर् न करोमि। अद्य रेकार्ड् तेनापि न क्रियते। अतः अद्य प्रिपेर् कृतं,
तद् प्रतिदिनं तु मया स्लैड् शो न क्रियते, यतोहि अत्र केवलं प्रक्रियादिकं नास्ति एव अस्मिन् ग्रन्थे, केवलं विषयाः एव सन्ति, पुस्तकं पाठ्यते। यदि न ज्ञायते चेत् अत्र स्क्रीन् शेर् कृत्वा दर्शयिष्यामि, अद्य प्रेषयामि, चिन्ता नास्ति। अस्तु, अतः त्रिमुनिव्याकरणम् इति प्रसिद्धं व्याकरणम्। किञ्च कश्चन अन्यः अपि अंशः अस्माभिः ज्ञेयः। अस्मिन् व्याकरणशास्त्रे द्वौ पन्थानौ, पन्थाः नाम मार्गः इत्यर्थः, विभागः इत्यर्थः। व्याकरणशास्त्रे द्वौ पन्थानौ, द्वौ विभागौ वर्तेते, विभागद्वयं वर्तते। कः विभागः? एकः प्रक्रिया विभागः, अपरः प्रमेय विभागः। प्रक्रिया विभागः प्रमेय विभागश्चेति प्रायः बहुभिः न श्रुतं स्यात्। कः एषः, कथम् एषः विभागः इति अस्माभिः एतावत्पर्यन्तमपि नैव ज्ञातं स्यात्, परन्तु अस्य ज्ञानम् अवश्यं भवेदेव। व्याकरणशास्त्रस्य द्वौ पन्थानौ प्रक्रियाभागः प्रमेयभागश्चेति। एषः प्रक्रियाविभागः नाम कः, प्रमेयविभागः नाम कः इति चेत् तत्र बहु व्याख्यानं कर्तुं शक्यते, परन्तु तावत् सर्वं मास्तु। संक्षेपेण एवं वयं वदामः। किमिति? प्रक्रियाभागः नाम लौकिकवैदिकशब्दानां निर्वचनं नाम व्याख्यानम्। इदानीं वयं पठामः, सन्धिप्रकरणं पठामः, समासप्रकरणं पठामः, पुनः कृत्यप्रत्ययाः, तद्धितप्रत्ययाः, कृत्प्रत्ययाः इति एतावत् पर्यन्तम् अस्माभिः यद्यत् पठितं तत्सर्वमपि प्रक्रियाविभागे अन्तर्भवति। अस्य शब्दस्य एषा प्रकृतिः, अयं प्रत्ययः। रामः इत्यत्र राम इति प्रकृतिः, सु इति प्रत्ययः। भवति इत्यत्र भू इति धातुः, तिङ् इति प्रत्ययः। इति वयं समासः, राज्ञः पुरुषः, राजपुरुषः, कुम्भकारः, पुनः किं दशरथस्य अपत्यं पुमा दाशरथिः, तद्धितप्रत्ययः। सन्धिः, मनोरथः इत्यत्र कश्चन सन्धिः, देवालयः इत्यत्र अकस्सवर्णे दीर्घः इति सन्धिः, कृष्णैकत्वम् इत्यत्र वृद्धिसन्धिः इति यद्यद्वयं पठितवन्तः एतावत् पर्यन्तं तत् सर्वमपि प्रक्रियाविभागे अन्तर्भवति। शब्दस्य व्याख्यानम्, इदानीं कृष्णैकत्वम् इति अस्ति, तस्य कथं निष्पत्तिः? कृष्ण प्लस एकत्वम्, अत्र वृद्धिरेचि इत्यनेन वृद्धिर्भवति इति उक्त्वा कृष्णैकत्वम् इति उदाहरणम् अस्माभिः दीयते। कुम्भकारः, कुम्भं करोति इति कुम्भकारः, अत्र उपपदसमासः इति उक्त्वा कुम्भकारशब्दस्य व्याख्यानं क्रियते। इत्थञ्च यत्र यत्र प्रकृति प्रत्यय कथन पूर्वकं शब्दस्य व्याख्यानं क्रियते, सः एव प्रक्रियाक्रमः, प्रक्रियाविभागः इति कथ्यते। ज्ञायते वा? एतावत् पर्यन्तम् अस्माभिः यद्यद् अधीतं व्याकरणसम्बद्धं तत् सर्वमपि अस्मिन् विभागे अन्तर्भवति। शब्दस्य व्याख्यानं कथं क्रियते? एषा प्रकृतिः, एषः प्रत्ययः इति उक्त्वा अत्र एषः सन्धिः भवति, अत्र एषः समासः भवति, अत्र दीर्घः भवति, अत्र लोपः भवति इत्येवम् अस्माभिः कथ्यते। तत् सर्वमपि अस्मिन् विभागे अन्तर्भवति, प्रक्रिया विभागः। यतोहि प्रक्रिया कथ्यते। आद्गुणः इत्यनेन गुणः भवति, वृद्धिरेचि इत्यनेन वृद्धिर्भवति, पुनः समासः भवति, षष्ठी इति सूत्रेण षष्ठी समासः भवति इत्येवं कार्याणि उच्यन्ते। शब्दस्य व्याख्यानं क्रियते, अतः सः प्रक्रिया विभागः। अपरः विभागः अस्ति, स एव प्रमेय विभागः। प्रमेयः
प्रमेयशब्दस्य कः अर्थः? श्रुतं वा? प्रमेयशब्दः, प्रमेय इति शब्दः क्वचित् श्रुतो वा? अप्रमेयः कुत्र अप्रमेयः नाम वा? अप्रमेयः विष्णुसहस्रनामे आगच्छति खलु, तस्य सः शब्दः उच्यते वा? आं मन्ये। अस्तु अस्तु। अत्र परन्तु सः विष्णुः इति नार्थः। अत्र प्रमेयशब्दस्य अर्थः आर्थिकः विचारः इत्यर्थः। अर्थसम्बद्धः विचारः प्रमेयविचारः। अर्थः नाम कः? इदानीम् अस्माभिः रामः इत्यत्र कथ्यते। राम इति प्रकृतिः अर्थात् प्रातिपदिकं, सु इति प्रत्ययः इति अस्माभिः कथ्यते। अस्मिन् प्रमेयविभागे तादृश प्रकृतेः अर्थः कः, प्रातिपदिकस्य अर्थः कः, प्रत्ययस्य अर्थः कः इति अर्थसम्बद्धः विषयः अत्र प्रस्तूयते। इदानीं धातुः भवति इत्यत्र भूधातुः अस्ति, तिङ् प्रत्ययः अस्ति। तादृश भूधातोः अर्थः कः, धात्वर्थः कः? तिङ् इति प्रत्ययः अस्ति, तिङ् प्रत्ययस्य अर्थः कः? समासस्य अर्थः कः? कः समासः इति विचार्यते अस्मिन् विभागे। तस्य समासस्य अर्थः कः इति अर्थविषयः उपस्थाप्यते अस्मिन् विभागे। अतः एव एषः विभागः आर्थिकविषयप्रस्तुतिः इति कथ्यते। आर्थिकः नाम अर्थसम्बद्धाः विषयाः यत्र प्रस्तूयन्ते स एव प्रमेयविभागः। प्रकृते अस्माभिः यः ग्रन्थः भूषणसारः पठ्यते सः भूषणसारः अत्र अन्तर्भवति, प्रमेयविभागेषु अन्तर्भवति। अत्र प्रकृतिः, प्रत्ययः, सूत्रम् इत्यादि किमपि नास्ति, केवलम् अर्थसम्बद्धाः विषयाः एव अत्र प्रस्तूयन्ते। अतः एषः प्रमेयसम्बद्धः ग्रन्थः अस्ति। ज्ञायते वा? समासस्य अर्थः कः? नै समासः इति कथ्यते। तत्र नयः अर्थः कः? अव्ययम् इति कथ्यते। अव्ययस्य अर्थः कः? पुनः धातोः अर्थः कः? तिङ् प्रत्ययस्य अर्थः कः? कृत् प्रत्ययस्य अर्थः कः? तद्धित प्रत्ययस्य अर्थः कः? इत्येवम् अर्थसम्बद्धाः विषयाः यत्र प्रस्तूयन्ते, यस्मिन् विभागे प्रस्तूयन्ते, कथ्यन्ते, स एव प्रमेयविभागः। इत्थञ्च व्याकरणशास्त्रे विभागद्वयम्, प्रक्रियाविभागः, प्रमेयविभागश्चेति। तत्र प्रक्रियाक्रमम् आधृत्य बहवः व्याकरणसम्बद्धग्रन्थाः प्रणीताः। एवमेव प्रमेयविभागं स्वीकृत्यापि बहवः व्याकरणग्रन्थाः निगदिताः सन्ति। तेषामपि ज्ञानम् अस्माकं स्यात्। व्याकरणसम्बद्धाः ग्रन्थाः के? अस्माभिः केवलं पाणिनिविरचित अष्टाध्यायी इति एकमेव ग्रन्थं वयं जानीमः। इदानीं भूषणसारः इति शब्दः श्रुतः। तर्हि अन्यानि कानि ग्रन्थानि सन्ति व्याकरणशास्त्रसम्बद्धानि इति चेत् तत्र विभागद्वयं कर्तव्यं। प्रक्रियासम्बद्धाः ग्रन्थाः, प्रमेयसम्बद्धाः ग्रन्थाः इति द्वेधा तत्र विभागः क्रियते। तत्र प्रक्रियासम्बद्धाः ग्रन्थाः एते भवन्ति। केवलं नाम एव शृण्वन्तु। तत्र ग्रन्थस्य नाम अस्माकं बुद्धौ स्यात्। अतः अत्र उच्यते रूपावतारः इति एकः ग्रन्थः। धर्मकीर्तिः तस्य वक्ता अस्ति। एवमेव काशिकावृत्तिः इत्यपि प्रक्रियासम्बद्धः ग्रन्थः। पुनः प्रक्रियाकौमुदी इति ग्रन्थः। सिद्धान्तकौमुदी पुनः लघुसिद्धान्तकौमुदी अपि अत्रैव अन्तर्भवति। सिद्धान्तकौमुदी इति कश्चन ग्रन्थः। प्रौढमनोरमा इति अपरः ग्रन्थः।
एवमेव शब्दकौस्तुभः इत्यपि ग्रन्थः सिद्धान्तकौमुदी प्रौढमनोरमा शब्दकौस्तुभः एतेषां वक्ता एक एव अस्ति भट्टोजिदीक्षितः सिद्धान्तकौमुद्याः रचयितापि भट्टोजिदीक्षितः प्रौढमनोरमा ग्रन्थस्य रचयितापि स एव शब्दकौस्तुभाख्य ग्रन्थस्य रचयितापि स एव पुनः बृहच्छब्देन्दुशेखरः इति कश्चन ग्रन्थः अस्ति लघुशब्देन्दुशेखरः इति अपरः ग्रन्थः अस्ति परिभाषेन्दुशेखरः इत्यपि ग्रन्थः अस्ति एतेषां त्रयाणां ग्रन्थानामपि रचयिता अस्ति नागेशभट्टः एते प्रक्रिया संबद्धाः ग्रन्थाः व्याकरणशास्त्रे विद्यमानाः ज्ञायन्ते वा अत्र पूर्वं तु विभागद्वयम् उक्तं प्रक्रिया विभागः पुनः प्रमेय विभागश्चेत् तत्र प्रक्रिया संबद्धाः ग्रन्थाः अपि बहु सन्ति प्रमेय संबद्धाः ग्रन्थाः अपि बहु सन्ति एते प्रक्रिया संबद्धाः ग्रन्थाः भवन्ति रूपावतारः इत्यारभ्य परिभाषेन्दुशेखरः इति पर्यन्तं नाम ग्रन्थाः एवमेव प्रमेय ग्रन्थाः अपि सन्ति केते संग्रहः इति कश्चन ग्रन्थः यद्यपि एषः ग्रन्थः अधुना नोपलभ्यते परन्तु पूर्वमासीत् इति श्रूयते संग्रहाख्यः ग्रन्थः सोऽपि ग्रन्थः प्रमेय विषये किम् उपलभ्यते सः ग्रन्थः विद्यते संग्रहः पुनः वाक्यपदीयम् तद् अग्रे अस्माभिः पठ्यते अग्रिम सेमिस्टर् मध्ये अस्माभिः वाक्यपदीयस्य अध्ययनं क्रियते सोऽपि कश्चन ग्रन्थः पुनः स्फोटसिद्धिः श्रूयते वा किमपि इंटरनेट समस्या आं महोदय सम्यक् श्रूयते पुनः स्फोटसिद्धिः इति अपरः कश्चन ग्रन्थः शब्दकौस्तुभः इति कश्चन ग्रन्थः अत्रापि अस्ति शब्दकौस्तुभग्रन्थः अत्रापि अस्ति एकः एव ग्रन्थः परन्तु शब्दकौस्तुभग्रन्थे प्रक्रिया विषयः अपि अस्ति प्रमेय विषयः अपि अस्ति अतः अत्रापि सः ग्रन्थः विक्षिप्तः अत्रापि अस्ति तत्रापि अस्ति तत्र प्रक्रिया विषयाः अपि सन्ति प्रमेय विषयः अपि अस्ति अतः शब्दकौस्तुभग्रन्थः उभयत्रापि अन्तर्भवति पुनः वैयाकरणमतोन्मज्जनम् इति कश्चन ग्रन्थः सः ग्रन्थः अधुना विचार्यते अस्माभिः वैयाकरणमतोन्मज्जनम् तत्र केवलं कारिकाः नाम श्लोकाः तत्र गद्यं नास्ति केवलं पद्यमेव पद्यात्मकः एषः ग्रन्थः वैयाकरणमतोन्मज्जनम् इति ग्रन्थः सोऽपि ग्रन्थः भट्टोजिदीक्षितेन विलिखितः अत्र केवलं प्रमेय विषयः एव अत्र उपलभ्यते पुनः बृहद्भूषणम् इति कश्चन ग्रन्थः भूषणसारः अधुना यः ग्रन्थः अस्माभिः पठ्यते सः ग्रन्थः भूषणसारः वैयाकरणसिद्धान्तमञ्जूषा इति कश्चन ग्रन्थः लघुमञ्जूषा इति ग्रन्थः परमलघुमञ्जूषा इति ग्रन्थश्च आहत्य 10 ग्रन्थाः प्रमेयसम्बद्धाः एवं च प्रक्रियासम्बद्धाः ग्रन्थाः अपि व्याकरणे सन्ति प्रमेयसम्बद्धाः ग्रन्थाः अपि व्याकरणे सन्ति तत्र तेषु मध्ये अस्माभिः भूषणसारः पठ्यते भूषणसारः कुत्र अन्तर्भवति प्रमेय विभागेषु अन्तर्भवति प्रमेयः नाम आर्थिकविषयः अर्थसम्बद्धाः विषयाः यत्र प्रस्तूयन्ते सः ग्रन्थः आर्थिकग्रन्थः प्रमेयग्रन्थः इति उच्यते ज्ञायते वा कथं ग्रन्थः आविर्भूतः अयं ग्रन्थः कुत्र अन्तर्भवति कस्मिन् विभागे अन्तर्भवति प्रमेय शब्दस्य अर्थः कः तत्र भूषणसारः एट प्रेजेंट वयं भूषणसारग्रन्थं पठामः प्रक्रिया इति अस्ति वा प्रमेय
अन्यथा टैप् कृतम्। भूषणसारः प्रमेयग्रन्थः अस्ति। प्रमेयः नाम आर्थिकविषयाः अत्र उपन्यस्ताः सन्ति। ग्रन्थस्य स्वरूपविषये अस्माभिः किञ्चित् द्रष्टव्यम्। अस्य ग्रन्थस्य रचयिता अस्ति कौण्डभट्टः। कौण्डभट्टः इति कश्चन वैयाकरणः, तेन भूषणसारः प्रणीतः अस्ति। परीक्षायाम् आगच्छति भूषणसार ग्रन्थस्य रचयिता कः इति चेत् एष एव कौण्डभट्टः। कौण्डभट्टः भूषणसारं विरचितवान्, भूषणसारग्रन्थस्य रचयिता अस्ति। तर्हि भूषणसारे कः विषयः, तस्य स्वरूपं किम्? किमिदं व्याख्यानग्रन्थो वा अथवा स्वतन्त्रग्रन्थो वा? ग्रन्थस्य स्वरूपं किमस्ति इति चेत् पूर्वत्र अस्माभिः उक्तं प्रमेयग्रन्थेषु वैयाकरणमतोन्मज्जनम् इति एकः ग्रन्थः अस्ति। तत्र श्लोकाः एव निगदिताः, श्लोकाः एव कथिताः इति पूर्वम् अस्माभिः उक्तम्। वैयाकरणमतोन्मज्जनम् इति ग्रन्थे ये ये श्लोकाः उक्ताः तेषां श्लोकानां व्याख्यानं भूषणसारे क्रियते। ज्ञायते वा? भूषणसारग्रन्थः श्लोकात्मकः इति नास्ति। वैयाकरणमतोन्मज्जनम् इति ग्रन्थे बहवः श्लोकाः, कारिकाः उपन्यस्ताः। तत्र विद्यमानाः ये श्लोकाः सन्ति तेषां विवरणं भूषणसारे क्रियते। अतः एषः वैयाकरणमतोन्मज्जनम् इति ग्रन्थस्य व्याख्यानभूतः ग्रन्थः। अत्र श्लोकाः उदाह्रियन्ते। यदि भवतां सकाशे पुस्तकमस्ति चेत् तत्र पश्यन्तु, प्रथमः श्लोकः, द्वितीयः श्लोकः, तृतीयः श्लोकः इति श्लोकः तत्र उदाह्रियते। सः श्लोकः कुतः स्वीकृतः इति चेत् ते श्लोकाः वैयाकरणमतोन्मज्जनम् इति ग्रन्थात् स्वीकृताः। तेषां विवरणं कौण्डभट्टेन अस्मिन् ग्रन्थे क्रियते। अतः एव लिखितं वैयाकरणमतोन्मज्जनम् इति ग्रन्थे विद्यमानानां कारिकाणां व्याख्यानम् अत्र क्रियते, अस्मिन् ग्रन्थे क्रियते। ज्ञायते वा? एषः स्वतन्त्रग्रन्थः एव, परन्तु स्वयं कौण्डभट्टेन विषयाः अत्र निरूपिताः। तेषां प्रमाणत्वेन अत्र विद्यमानाः श्लोकाः स्वीक्रियन्ते। तान् श्लोकान् स्वीकृत्य तेषाम् अर्थविवरणम् एषः करोति अस्मिन् भूषणसारग्रन्थे। इति ग्रन्थस्य स्वरूपम्। इत्थञ्च ग्रन्थस्य स्वरूपम् एवं भवति। सर्वादौ श्लोकः उदाह्रियते। वैयाकरणमतोन्मज्जने विद्यमानः श्लोकः आदौ प्रस्तूयते, अनन्तरं तस्य विवरणम्। प्रथमश्लोकः प्रथमश्लोकस्य विवरणम्, द्वितीयश्लोकः द्वितीयश्लोकस्य विवरणम्, तृतीयश्लोकः तृतीयश्लोकस्य विवरणम्। एवं तत्र यः क्रमः अस्ति तमेव क्रमं, तदनुसारेण ते श्लोकाः अत्रापि उच्यन्ते, तेषां विवरणं च अत्र दीयते। इति ग्रन्थस्य स्वरूपविषयः। किञ्च अस्मिन् ग्रन्थे 14 प्रकरणानि सन्ति। अत्र लिखितानि धात्वर्थप्रकरणं, लकारार्थप्रकरणं, सुबर्थ, नामार्थ, समासशक्ति, शक्ति, नयर्थ, निपातार्थ, त्वादिभावप्रत्यय, देवताप्रत्ययार्थ, अभेदैकत्वसंख्यानिर्णयः, संख्याविवक्षार्थनिर्णयः, त्वाद्यर्थनिर्णयः, स्फोटनिर्णयः इति 14 प्रकरणानि सन्ति। एतेषां विषये चिन्ता मास्तु, यतोहि अध्ययने एतेषां समन्वयः न भवति। केवलम् अत्र विद्यमानं प्रकरणद्वयमेव अस्माभिः अधुना पठ्यते। धात्वर्थप्रकरणं, लकारार्थप्रकरणं चेति द्वयमेव प्रकरणम् अस्माकं सिलबस् मध्ये अस्ति। अतः अन्येषां विषये चिन्ता मास्तु, केवलम् उभयविधप्रकरणमेव। संक्षेपेण अत्र कः अर्थः भवन्तः ज्ञातुं शक्नुवन्ति। धात्वर्थप्रकरणं
मया उक्तं प्रमेयः नाम अर्थसम्बद्धः विषयः। प्रकृत प्रथमप्रकरणे धातोः अर्थः विचार्यते। धातोः अर्थः कः? धातोः तिङ् प्रत्ययाः भवन्ति। तदनुरोधेन तिङ् प्रत्ययानामपि अर्थः अत्र विव्रियते। धातोः अर्थः कः? तिङ् प्रत्ययस्य अर्थः कः? तत्रापि वैयाकरणानाम् अभिप्रायः कः? न्यायशास्त्रमस्ति, तत्र नैयायिकानाम् अभिप्रायः कः? वेदान्तशास्त्रमस्ति, वेदान्तशास्त्रे अर्थः कः? मीमांसाशास्त्रे धातोः अर्थः कः? इत्येवं रीत्या व्याकरणसिद्धान्तः अपि अत्र उपस्थाप्यते। तेन सह अन्येषामपि अभिप्रायः अत्र संगृह्यते अस्मिन् प्रकरणे इति धात्वर्थप्रकरणं। पुनः लकारार्थप्रकरणम् इति चेत् वयं जानीमः एव, दशलकाराः सन्ति। लट् इत्यारभ्य लृङ् पर्यन्तं दशलकाराः सन्ति। तेषाम् अर्थः कः? अस्माभिः उच्यते वर्तमाने लट्, भविष्यति लृट् इत्येवम् उच्यते। तत्र वर्तमानत्वं नाम किम्? भविष्यत्वं नाम किम्? भूतत्वं नाम किम्? इत्येवं सर्वेषामपि अर्थः अस्मिन् प्रकरणे विचार्यते। अतः युष्माकं क्लेशः मास्तु, वयं सूत्राणि न जानीमः, अर्थं न जानीमः इति चिन्ता एव मास्तु। अत्र सूत्रमपि अनपेक्षितं, सूत्रार्थः अनपेक्षितः, उदाहरणम् इत्यादिकं सर्वम् अनपेक्षितम्। अत्र सूत्राणि अधिकतया न आगच्छन्त्येव, क्वचित् आगच्छन्ति, बहु अल्पानि सूत्राणि। अतः अस्माभिः सिद्धान्तकौमुदी न पठिता, लघुसिद्धान्तकौमुदी न पठिता इति चिन्ता एव मास्तु। अत्र तानि सूत्राणि न आगच्छन्त्येव, केवलम् अर्थाः एव विचार्यन्ते। प्रायः अत्र क्लेशः न अनुभूयते इति अहं चिन्तयामि। इति अत्र 14 प्रकरणानि सन्ति। तत्र प्रकरणद्वयम् अस्माभिः पठ्यते, धात्वर्थप्रकरणं पुनः लकारार्थप्रकरणं चेति। अत्र सन्देहाः सन्ति वा? संशयाः सन्ति वा अत्र? न भगिनि। एवम् उच्यते चेत् ज्ञातुं शक्नुवन्ति वा, अथवा क्लेशः भवति वा? मन्ये व्याकरण मतोन्मज्जन अर्थः कः? मत विमज्जनम्। तत्र अर्थः न परिशील्यते, तत्र कश्चन संज्ञाशब्दः तावदेव। या वैयाकरणमतस्य उन्मज्जनम् इति नास्ति, तथापि वक्तुं शक्यते। इदानीं तत्र बहवः दार्शनिकाः सन्ति, नैयायिकाः, मीमांसकाः, पुनः वेदान्तिनः। तेषां ये सिद्धान्ताः सन्ति, तत्र तान् सर्वान् अपि कण्ठयित्वा व्याकरणसिद्धान्तः तस्मात् बहिरानीयते इति वक्तुं शक्यते। किन्तु तत्र विशिष्य तत्र शब्दे अर्थः नोच्यते। वैयाकरणमतोन्मज्जनम् इति कश्चन संज्ञाशब्दः नेम् तावत्, तस्य समन्वयः यथावत् भवति इति नास्ति। महोदय, एकस्यैव धातोः न्याये एकः अर्थः, वेदान्ते एकः। तत्र एकस्य धातोः अर्थः इति नोच्यते, अत्र नोच्यते। सामान्यतया सर्वत्रापि धातुः अस्ति भवति खलु, भूधातुः, कृधातुः, एदधातुः इति धातुः अस्ति खलु। सामान्यतया सर्वत्र विद्यमानः यः धातुः, तस्य अर्थः कः? फलं व्यापारः इति उच्यते अस्माभिः। फलं व्यापारः, सः अर्थः विचार्यते। प्रत्येकमपि धातुं स्वीकृत्य भूधातोः एषः अर्थः, कृधातोः एषः अर्थः इति नोच्यते। ते अर्थाः पाणिनिना उक्ताः एव, परन्तु अत्र सर्वत्रापि विद्यमानः यः धातुरिति सामान्यमस्ति, तं स्वीकृत्य तस्य अर्थः कः, तिङ् प्रत्ययस्य अर्थः कः इति विचारः। तत्र बहवः आक्षेपाः भवन्ति। नैयायिकाः वदन्ति भवद्भिः यदुच्यते तदा समीचीनम् इति नैयायिकाः वदन्ति, वैयाकरणान् उद्दिश्य। मीमांसकाः अपि आगच्छन्ति, वैयाकरणानाम् अभिप्रायः असमीचीनः इति वदन्ति। पुनः वेदान्तिनः आगच्छन्ति, भवतां यः अर्थः अस्ति सः असमीचीनः इति तेपि वदन्ति। तेषां सर्वेषामपि वैयाकरणैः किम् उत्तरं दीयते, किं समाधानं कथ्यते
एवं कलहः एव अस्ति अस्मिन् ग्रन्थे केवलं कलहः प्रश्नः समाधानं प्रश्नः समाधानम् एवं रीत्या एव वर्तते एषः ग्रन्थः धन्यवादः अस्तु इति ग्रन्थस्य स्वरूपविषये इतः परम् अस्माभिः प्रत्येकप्रकरणमपि विभज्य पठ्यते धात्वर्थप्रकरणम् अथवा लकारार्थप्रकरणं तत्र लकारार्थप्रकरणं किञ्चित् संक्षेपेण अस्ति अतः आदौ तत् पठामः धात्वर्थप्रकरणं प्रायः शिवानी मैम पाठयति अहं लकारार्थप्रकरणं पाठयामि तत् लकारार्थप्रकरणम् अल्पम् अस्ति तत्तु ज्ञातुं शक्यते दशलकाराणाम् अर्थाः के अत्र सन्देहाः सन्ति वा किमपि वक्तव्यं वा मैडम पुनरेकवारं स्पीड में वदतु स्पीड में वदतु नाम अत्र दर्शयिष्यामि अत्र पश्य अत्र इदानीम् उपोद्घातः अत्र किं षट् वेदाङ्गाः वेदाङ्गानि अत्र उक्तानि तेषु अङ्गेषु मध्ये व्याकरणं प्रधानं मुखं व्याकरणं स्मृतम् इति शिक्षाकाराणाम् उक्तिः अस्ति अतः षडङ्गेषु व्याकरणं प्रधानं भवति तत्र व्याकरणं नवविधम् अस्ति ऐन्द्रं चान्द्रं काशकृत्स्नम् इत्यादि नवविधेषु व्याकरणेषु पाणिनीयं व्याकरणं सर्वश्रेष्ठम् कुतः इति चेत् तत्र वैदिकशब्दानां व्याख्यानम् अपि क्रियते लौकिकशब्दानामपि व्याख्यानं क्रियते अतः पाणिनीयव्याकरणं सर्वश्रेष्ठम् किन्तु तेन सह अत्र व्याकरणं त्रिमुनिव्याकरणम् इति कथ्यते केवलं पाणिनेः अभिप्रायः एव अत्र न स्वीक्रियते तेन सह कात्यायनमहर्षेः पतञ्जलिमहर्षेश्च अभिप्रायः अत्र उच्यते पाणिनिः सूत्राणि कथयति कात्यायनः वार्तिकानि कथयति पतञ्जलिः महाभाष्यं कथितवान् अस्ति अतः त्रयाणां मुनीनां समाहारः त्रिमुनिव्याकरणं पुनः व्याकरणशास्त्रे विभागद्वयमस्ति प्रक्रियाविभागः प्रमेयविभागः प्रक्रियाविभागे लौकिक-वैदिक उभयविधशब्दानां व्याख्यानं क्रियते प्रमेयविभागे अर्थसम्बद्धाः विषयाः कथ्यन्ते तत्र प्रक्रियासम्बद्धाः ग्रन्थाः अपि व्याकरणे सन्ति ते अत्र लिखिताः प्रक्रियासम्बद्धाः ग्रन्थाः ग्रन्थस्य नाम एतद्भवति ग्रन्थस्य कर्तुः नाम अत्र उपक्षिप्तम् अतः ग्रन्थः ग्रन्थस्य कर्ता एते प्रक्रियाप्रधानाः ग्रन्थाः भवन्ति एवमेव प्रमेयसम्बद्धाः ग्रन्थाः अपि सन्ति तेषां नाम अत्र विलिखितमस्ति प्रमेयसम्बद्धाः ग्रन्थाः एते एतेषु मध्ये अन्यतमः अस्ति भूषणसारग्रन्थः प्रक्रियाप्रधानः प्रमेयप्रधानः ग्रन्थः अस्मिन् ग्रन्थे किमस्ति इति चेत् वैयाकरणमतोन्मज्जनम् इति कश्चन श्लोकात्मकः ग्रन्थः अस्ति तत्र विद्यमानानां कारिका इस् इक्वल् टु श्लोकः तेषां व्याख्यानम् अस्मिन् ग्रन्थे क्रियते अस्य ग्रन्थस्य रचयिता अस्ति कौण्डभट्टः किञ्च अस्मिन् ग्रन्थे 14 प्रकरणानि सन्ति तत्र अध्ययनार्थं प्रकरणद्वयम् अस्ति धात्वर्थप्रकरणं लकारार्थप्रकरणं चेति धात्वर्थप्रकरणे धातोः अर्थः तिङर्थश्च उच्यते लकारार्थप्रकरणे दशलकाराणाम् अर्थाः उच्यन्ते इति संक्षेपः इदानीम् अद्य तु मया उक्तम् इतः परं भवद्भिः उक्तं कक्षायाः अन्ते कः अंशः ज्ञातः इति भवद्भिः उक्तम् अथवा पुनः परेद्यः आगामिदिने भवद्भिः उक्तम् अस्तु अत्र संशयाः सन्ति वा अन्यथा समापयामि महोदय अत्र धात्वर्थप्रकरणे धातोः अर्थः तथा तिङः अर्थः इति उक्तं खलु तिङ इति प्रत्ययः खलु तिङ इति प्रत्ययः धातोः अर्थः इत्युक्ते प्रत्ययार्थः अपि अन्तर्भवति सत्यं भवत्याः प्रश्नस्य आशयः कुतः धात्वर्थप्रकरणम् इत्येव अस्ति तिङर्थप्रकरणम् इति कुतः नास्ति इति स्यात् यतोहि उभयोः अर्थः विचार्यते खलु तत्र एषः एतत् समाधानं भवति तत्र धातुः अस्ति तिङ् प्रत्ययः अस्ति तयोर्मध्ये धातोः प्राधान्यं तत्र कथ्यते धातुः सर्वश्रेष्ठः हीरो
राजा भवति धातु अतः प्रकरणस्य नाम धात्वर्थप्रकरणम् इति ग्रन्थकारेण स्थापितम् धातुः अपि अस्ति तिङ् प्रत्ययाः अपि सन्ति उभयोः अर्थः अस्मिन् प्रकरणे विचार्यते परन्तु तयोर्मध्ये मेजारिटी धातोः अस्ति अतः सः प्रमुखः भवति राजा भवति अतः धात्वर्थप्रकरणम् इति तत्र नाम स्थापितम् अस्तु अस्तु धन्यवादः अस्तु अस्तु तर्हि समापयामः श्वः यद्यपि कक्षा नास्ति किन्तु अद्य आरब्धं खलु द्वितीयविघ्नः मा भूत् इत्येतदर्थं केवलं 10 निमेषाः वा 15 निमेषाः स्वीकरोमि कदा इति अनन्तरं सूचयामि अद्य सायं वा अथवा श्वः प्रातः वा समयस्तु मया उच्यते यद्यपि नास्ति पुनः आक्षेपं मा कुर्वन्तु श्वः नास्ति कक्षा शनिवासरे कक्षाः न भविष्यन्ति किन्तु अद्य आरब्धं खलु प्रथमवारम् आरब्धं द्वितीयविघ्नः मा भूत् इत्येतदर्थं श्वः एकः श्लोकः वा पाठ्यते तावत् केवलं 15 मिनिट्स् तावदेव पाठ्यते शक्यते खलु युष्माकं सहमतिः अस्ति इति चिन्तयामि भवद्भिः टैम् टेबल् मध्ये न दत्तं पुनः पाठ्यते वा इति मा पृच्छन्तु अस्तु यदि विरोधः नास्ति चेत् श्वः किञ्चित् पाठ्यते तावत् पुनः आगामि वासरे न पाठ्यते केवलम् अस्मिन् वासरे एव साटर्डे स्वीकरोतु तावत् श्वः प्रभाते वा प्रभाते एव स्वीकरोमि प्रभाते एव स्वीकरोमि समयः कः इति अहं वदामि इतोपि एका कक्षा अस्ति तस्याः समाप्त्यनन्तरं वा ततः पूर्वं वा करोमि ग्रुप् मध्ये ग्रुप् मध्ये एव स्थापयामि ग्रुप् मध्ये अस्तु किमपि वक्तव्यं वा अन्यथा समापयामि अस्तु श्वस्तनपाठस्य ध्वनिमुद्रणं लभ्यते तस्य व्यवस्थां कुर्मः अद्य तु ध्वनिमुद्रणं नास्ति यतोहि अहम् आगन्तुं न शक्नोमि चिन्ता श्वः आरभ्य तस्य परिहारः सूच्यते अद्य क्रियते रेकार्डिङ्ग् श्वः आरभ्य कुर्मः अस्तु